साम्राट् अशोकः तक्षशिलायाः विद्रोहं शमयित्वा आगच्छन्तम् अशोकं मारयितुं सुषेणेन कृतः प्रयत्नः विफलः जातः। ज्येष्ठपुत्रस्य एतादृशं दुर्व्यवहारं दृष्ट्वा राजा दिग्भ्रान्तः। राजकुमारयोः अन्यतमः उज्जयिनीं प्रति प्रेषणीयः इति सः निर्णीतवान्। राजधानीतः पाटलीपुत्रतः अन्यत्र गन्तुं सुषेणः न इष्टवान् इति कारणेन राजा अशोकम् आहूतवान्। तदनन्तरं स्वसमीपम् आगत्य नमस्कृतवन्तम् अशोकम् उपविशतु इति संज्ञया सूचयित्वा राजा बिन्दुसारः शय्यायाः उत्थाय उपविश्य, आयि अशोक, युद्धे जयप्राप्तिः यथा तथैव अव्यवस्थितस्य शासनव्यवहारस्य समीकरणम् अपि प्रधानम्। भवन्तौ द्वौ अपि कुमारौ मम नेत्रीभूतौ स्तः। प्रथमं कार्यं भवान् यशस्वितया निरूढवान् अस्ति। अपरस्मिन् कार्ये अपि भवतः सामर्थ्यस्य परीक्षां कर्तुम् इच्छामः इति उक्तवान्। तदा अशोकः विनम्रतया उक्तवान्, आर्य, मया किं करणीयमिति आज्ञाप्यताम् इति। समृद्धायाः अवन्त्याः राजधानी उज्जयिनी। सर्वदृष्ट्या अपि तक्षशिलातः अपि सा श्रेष्ठा। तत्रत्यः अस्माकं राजप्रतिनिधिः अकस्मात् दिवङ्गतः अस्ति। भवान् तत्र गत्वा शासनं कर्तुं शक्नोति किम् इति पृष्टवान् राजा। पितुः इच्छापूर्णं महासौभाग्याय मन्ये अहम् इति उक्तवान् अशोकः अविचलस्वरेण। महान् प्रमोदः सञ्जातः। योग्यः व्यवहारः भवतः। क्षिप्रानद्याः तीरे स्थितायां तस्यां नगर्याम् अस्माकम् अधिकारिणः अधुनापि बहवः सन्ति। यदि भवान् इच्छति तर्हि विश्वासार्हान् अधिकारिणः पाटलीपुत्रतः नेतुम् अपि अर्हति। भवान् शीघ्रमेव उज्जयिनीं प्रति प्रतिष्ठताम् इति उक्तवान् राजा। यथा प्रभोः आज्ञा इति उक्त्वा पितरं नमस्कृत्य ततः साक्षात् मातुः समीपं गतवान् अशोकः। पितुः आदेशस्य विषयं मातरं निवेद्य, अहम् उज्जयिनीं गमिष्यामि, आशिषा माम् अनुगृह्णातु इति उक्त्वा तां नमस्कृतवान्। तदीयं वचनं श्रुत्वा तस्य माता सुभद्रा आश्चर्यचकिता दुःखिता च भूत्वा, रे पुत्र, भवतः दर्शनेनैव मम दुःखम् अपगच्छति इति कारणेनैव अशोकः इति भवतः नाम कृतवती आसम्। भवतः दर्शनेन विना अहं कथं जीवामि, अथवा भवतः दूरगमनम् एकया दृष्ट्या उत्तममेव। तथापि भवान् यावत् सकुशलं न प्रत्यागमिष्यति तावत् चिन्ता तु भविष्यति एव। भवतु नाम जागरूकतया गत्वा आगच्छतु वत्स इति वदन्ती नमस्कृतवन्तं तम् उन्नीतवती अश्रूणि स्रावयन्ती। अम्ब, विना कारणं भीतिः न युक्ता, अलम् आतङ्केन मम दूरगमनं युक्तमेव इति उक्तवती खलु भवती? तत् किमर्थम् इति पृच्छन् अशोकः मातुः पार्श्वे उपविष्टवान्। दूरे विद्यमानायाम् उज्जयिन्यां भवान् सुरक्षितः सुखी च भवेत् इति काचित् निरीक्षा मम। अत्र भवतः प्रबलाः शत्रवः सन्ति इति मम अन्तरङ्गं वदति। येषा मम कल्पना एव स्यात् कदाचित्। क्वचित् अन्यत् अपि भासते यत् दुष्टाः तत्रापि न आगमिष्यन्ति इति कथं वक्तुं शक्यते इति। यथा कथञ्चित् स्यात् नाम। भवान् तु आत्मरक्षणविषये सर्वदा जागरूकः तिष्ठतु। मम आशीर्वादाः सदा भवति भविष्यन्ति एव इति हस्तद्वयम् अपि अशोकस्य शिरसि स्थापयन्ती उक्तवती माता सुभद्रा।
एकस्मिन् शुभदिने उषः काले अशोकः सहस्रेण अङ्गरक्षकैः सह उज्जयिनीं प्रति प्रस्थितवान्। अपराह्णे ते विदिशायाः कस्यचित् पर्वतस्य उपत्यकायां विद्यमानं कञ्चित् ग्रामं प्राप्तवन्तः। लघुभिः पर्वतैः आवृतः सः कश्चित् अल्पः ग्रामः। ग्रामे अनेके देवालयाः बौद्धमन्दिराणि च आसन्। तस्मिन् ग्रामे बुद्धवंशजाः सत्पुरुषाः शक्याः केचन बहोः कालतः वसन्ति स्म। विदिशायाः शाक्यनामकः अशोकम् आदरेण स्वागतीकृत्य तस्य आतिथ्यार्थं सर्वाः व्यवस्थाः कृतवान्। परम् अशोकः ग्रामतः बहिः स्थिते प्रदेशे एव वसतिः भवतु मम इति सूचितवान्। तस्य आज्ञानुगुणं भटाः पर्वतस्य उपरि समतलप्रदेशे वस्त्रेण वसतिं निर्मितवन्तः। रात्रौ भोजनं कृत्वा तत्रैव निश्चिन्ततया शयनं कृतवान् अशोकः। प्रभाते अरुणोदयसमये सः जागरितः अभवत्। सः उत्थाय बहिः आगतवान्। परितः स्थितः परिसरः तु धूमेन इव तुषारेण आवृतः आसीत्। तस्मिन् प्रशान्ते मनोहरे पर्वतखातप्रदेशे विहर्तुम् इच्छन् अशोकः अङ्गरक्षकान् निवार्य एकाकितया मन्दं गतवान्, प्रकृतिसौन्दर्यम् आस्वादयन्। पक्षिणां कलरवं विहाय तत्र न कोऽपि अन्यः शब्दः आसीत्। उदयपर्वते सूर्यः तदा एव उदयमानः आसीत्। तुषारसमूहं विदीर्य आगच्छतां सूर्यकिरणानां सौन्दर्यम् अत्यन्तं मनोहरम् आसीत्। शीतले वायौ एकत्र स्थित्वा मनोहराणि दृश्याणि पश्यन् अशोकः अग्रे गमनाय पादम् उन्नीतवान्। तावता तिष्ठतु तिष्ठतु इति कश्चन स्वरः श्रुतः। तं श्रुत्वा अशोकः कस्याः एषः मधुरध्वनिः इति ज्ञातुम् इच्छन् परिवृत्य दृष्टवान्। अनतिदूरे काचित् सुन्दरी युवतिः तेन दृष्टा। तुषाराणाम् आवरणात् सद्यः एव आकाशात् अवतीर्णा काचित् देवता इव सा तेन दृष्टा। अवरोधार्थं क्षम्यताम्, अग्रे एकः महान् खातः अस्ति इति उक्तवती सा युवतिः। तावती काले तुषारः किञ्चिदिव अपगतः आसीत् इति कारणेन सर्वं स्पष्टतया दृश्यते स्म। अशोकः पुरतः दृष्टवान्। तत्र महान् खातः दृश्यते स्म। खातस्य उत्सङ्गे स्थितवन्तम् आत्मानं ज्ञात्वा सः दिग्भ्रान्तः। एकं पदं यदि सः अग्रे स्थापितवान् स्यात् तर्हि खाते अपतिष्यत्, कण्टकमये खाते मृतः अपि अभविष्यत्। अशोकः परिवृत्य पुनः तां युवतीं दृष्टवान्। सा शिरः अवनमय्य भवतः एकान्तस्य भङ्गः कृतः यत् तदर्थम् अहं क्षन्तव्या युवराज इति उक्तवती। भवत्याः क्षमायाचनं किमर्थम्? यदि भवती मां न अजागरिष्यत् तर्हि अहम् इदानीं सजीवः न अभविष्यम् इति उक्तवान् अशोकः। अहं भवन्तं न रक्षितवती। शाक्तमुनेः बुद्धस्य अनुग्रहेण भवान् रक्षितः इति उक्तवती सा युवतिः। भवती का? असमये अत्र किं कुर्वती अस्ति? इति पृष्टवान् अशोकः। अस्य राज्यस्य नाम एव मम नाम अपि विदिशा इति। अत्रत्यः शाक्तराजः एव मम पिता। समीपे एव गुहायां विद्यमानस्य वृद्धसन्न्यासिनः परिचार्यं कृत्वा प्रतिगच्छन्ती अस्मि इति उक्तवती सा युवती। विदिशायाः वाक्शैली रूपं च अशोकाय बहु अरोचत।
तस्याः सरलं सुन्दरं च मुखं मुग्धं मनोहरी आकर्षकं च आसीत्। युवराज्ञी विदिशे, भवत्यै कथं कृतज्ञताः समर्पणीयाः इति अहं न जानामि इति उक्तवान् अशोकः। अहं न युवराज्ञी युवराज इति उक्तवती विदिशा। आम्, भवती न युवराज्ञी, अपि तु ततोपि श्रेष्ठा। भवती मम प्राणरक्षिका देवता एव इति उक्तवान् अशोकः। युवराजवर्य, अहं भवतः प्राणान् न रक्षितवती। अहं शाक्यमुनेः बुद्धस्य भक्तस्य सेवां कृत्वा प्रत्यागच्छन्ती आसम्। अतः बुद्धस्य अनुग्रहेणैव भवान् रक्षितः। अत्र मम प्रयत्नः कोऽपि नास्ति इति उक्त्वा ततः गतवती विदिशा। अशोकस्य मनः पुनश्च अन्तर्लीनम् अभवत्। अयं प्रपञ्चः कियान् विशालः अस्ति। अत्र अनन्तानि सुन्दरदृश्यानि सन्ति। अद्य कीदृशीं करुणां दृष्टवान् अहम्। अद्यपर्यन्तम् अपि अहं राजभवने द्वेषासूयवैरत्वादीनां मध्ये एव जीवनं यापितवान्। तद्विहाय अन्यत् किं वा आसीत् मम जीवने इति चिन्तयन् सः किञ्चित् अटित्वा स्ववसतिं प्रत्यागतवान्। आदिनम् अत्रैव विश्रान्तिः स्वीकरणीया। श्वः एव उज्जयिनीं प्रति प्रस्थानम् इति निश्चित्य सः अङ्गरक्षकान् उद्दिश्य, इतः परं श्वः सूर्योदयानन्तरम् एव अस्माकं प्रयाणस्य आरम्भः। अतः मम एकान्ततायाः भङ्गः, ग्रामजनानां क्लेशः च यथा न स्यात्, तथा भवन्तः स्वेच्छया कालं यापयितुम् अर्हन्ति इति उक्तवान्। पश्चात् अशोकः क्षिप्रानद्यां स्नात्वा पर्वतस्य उपरि खाते च स्वेच्छया विहारं कृतवान्। आदिनम् अङ्गरक्षकाः तस्य समीपं न आगतवन्तः एव। ते ग्रामे तिस्रः नर्तकीः दृष्टवन्तः। सुन्दरीभिः ताभिः सह केचन वादकाः अपि आसन्। ताः नवरसाभिव्यञ्जनगानेन नृत्येन च सैनिकान् तोषितवत्यः। अन्ते सैनिकाः, अद्य रात्रौ अस्माकं वसतिं भोजनार्थम् आगच्छन्तु इति ताः अनुरोधपूर्वकम् उक्तवन्तः। सैनिकानां वचनं श्रुत्वा ताः सहर्षम् उक्तवत्यः, तत् अस्माकं परमं सौभाग्यम्। निश्चयेन वयं तत्र आगमिष्यामः। यदि भवन्तः इच्छन्ति तर्हि पाककार्ये वयं साहाय्यं करिष्यामः अपि इति। सैनिकाः अस्तु इति अङ्गीकृतवन्तः। तस्मिन् सायङ्काले शाक्यराजः अशोकसमीपम् आगत्य, कृपया अद्य रात्रौ मम गृहं भोजनार्थम् आगच्छतु इति आमन्त्रितवान्। तदा अशोकः, कदापि अपरिचितैः दीयमानः आहारः न सेवनीयः एव इति प्रधानमन्त्रिणा सेनाधिपतिना च दत्तां सूचनां यद्यपि स्मृतवान्, तथापि अपरिचिते अपि सज्जने शाक्यराजे विश्वस्य तस्य आमन्त्रणम् अङ्गीकृतवान्। तत्र गमनेन विदिशायाः दर्शनमपि भविष्यति इति सः चिन्तितवान्। तस्यां रात्रौ महाराजस्य परिवारस्य जनाः षड्रसोपेन भूरिभोजनेन अशोकं तोषितवन्तः। सर्वं पाकं विदिशा तस्याः माता च सज्जीकृतवत्यौ आस्ताम्। दीपस्य मन्दप्रकाशे विदिशायाः प्रशान्तं मुखं दृष्ट्वा अशोकः बहु सन्तुष्टः। भोजनसमाप्तिसमये अशोकः मेघावृतः आसीत् इति कारणेन शाक्यराजः तस्य सहकारिणः च स्वयं दीपं गृहीत्वा मार्गदर्शनं कुर्वन्तः अशोकं तस्य वसतिं प्रापय्य गतवन्तः। अशोकस्य आगमनस्य किञ्चित् समयानन्तरं लघुप्रमाणेन वृष्टिः आरब्धा। अर्धरात्रसमयः। अशोकः गाढनिद्रायाम् आसीत्। तदा अकस्मात्
अब्रह्मण्यम् इति उच्चैः कस्याश्चित् स्त्रियाः ध्वनिं श्रुत्वा सः जागरितः अभवत्। वसतेः अन्तः कृष्णवेषधारिणौ उभौ तेन दृष्टौ। तयोः अन्यतरः हस्तेन प्रकाशमानं खड्गं प्रहर्तुम् उन्नीतवान् आसीत्। अनुक्षणम् अशोकः शय्यातः उत्प्लुत्य शय्यायाः अधः स्थितं स्वस्य खड्गम् आकृष्य तौ ग्रहीतुं प्रयत्नं कृतवान्। तावती काले तौ उभौ अपि वसतेः बहिः आगत्य पलायितवन्तौ। अङ्गरक्षकान् आह्वयन् अशोकः तौ अनुसृतवान्, किन्तु तस्मात् पूर्वमेव तत् व्यक्तिद्वयमपि अनुसृत्य गच्छन्तम् अन्यं कञ्चित् जनं सः दृष्टवान्। अशोकः वेगेन गत्वा एकां व्यक्तिं पातितवान्। तावती काले अनुसरन् आगतः सः जनः अन्यां व्यक्तिं गृहीतवान्। गृहीते ते द्वे अपि महिले एव। तावती काले केचन रक्षकाः धावन्तः तत्र आगतवन्तः। तदा मेघाः आकाशे न आसन्। चन्द्रिकायाः निर्मलः प्रकाशः तत्र सर्वत्र प्रसृतः आसीत्। रक्षकाः ते द्वे महिले दृष्ट्वा नितराम् आश्चर्यचकिताः। याः तिस्रः पूर्वदिने तान् नृत्येन गीतेन च तोषितवत्यः आसन् तासु अन्यतमे आस्ताम् एते। युवराजम् अशोकं मारयितुम् एव ते उभे आगते आस्ताम्। मध्यरात्रे मां कः जागरितवान् इति चिन्तयन् अशोकः तं जनं सूक्ष्मतया दृष्टवान्, यश्च तस्य गमनात् पूर्वमेव अपराधिनम् अनुसृतवान् आसीत्। सः जनः न अन्यः अपितु विदिशा एव आसीत्। अशोकस्य मुखे आश्चर्यभावं पश्यन्ती विदिशा ह्यः भवतः सैनिकान् तोषयन्ती नर्तकीः दृष्ट्वा मम मनसि संशयः उत्पन्नः। ताः सामान्याः नर्तक्यः इव न आसन्। तासां चातुर्यम् अत्यधिकजागरूकतया युक्तः व्यवहारः च मयि सन्देहम् अजनयत्। रात्रौ वृद्धसन्न्यासिनः परिचार्यं कृत्वा प्रत्यागमनसमये भवतः वसतिसमीपम् अन्यैः कैश्चित् जनैः सह आगच्छन्त्यौ एते अहं दृष्टवती। तदा यदि अहं विरोधम् अकरिष्यं तर्हि ताः माम् अमारयिष्यन्। अदृष्टवशात् तत्समये मम अनुजः तत्र आगतवान्। अहं तम् अत्रैव तिष्ठतु इति उक्त्वा एतयोः पृष्ठतः गौप्येन आगतवती। तयोः अन्यतमा यदा भवतः वसतेः पुरतः स्थित्वा खड्गं गृहीतवती दृष्ट्वा तदा अहम् इतः परं विलम्बेन हानिः भवेत् इति विचिन्त्य उच्चैः आक्रोशनं कृतवती इति उक्तवती। एवं तर्हि द्वितीयवारमपि मम प्राणरक्षिका विदिशा एव इति उक्तवान् अशोकः। न, बुद्धस्य अनुग्रहेणैव भवान् रक्षितः इति अहं पुनः अपि भवन्तं निवेदयितुम् इच्छामि इति उक्तवती विदिशा। अशोकः मौनं शिरः चालितवान् अङ्गीकारं सूचयन्। अपि च आत्मानं मारयितुं प्रयत्नं कृतवत्यौ सूक्ष्मतया दृष्ट्वा स्ववसतिं प्रति प्रस्थितवान्। विद्रोहिषु द्वे तु गृहीते। अन्यान् सैनिकाः सर्वत्र अन्विष्टवन्तः, किन्तु बहुधा अन्वेषणेनापि कोऽपि न लब्धः। अत्रान्तरे पर्वतस्य अधः प्रतीक्षमाणः विदिशायाः अनुजः यशः गुल्मानां मध्ये निलीय उपविष्टवन्तं कञ्चित् दृष्टवान्। यशं दृष्ट्वा सः पलायितुम् इच्छन् नदीसमीपं गतवान्। नद्यां तस्य उत्प्लवनात् पूर्वम् एव यशः तं गृहीत्वा बद्धवान्। एवं गृहीतं तं पुरुषं द्वे महिले च बद्ध्वा सैनिकाः अशोकस्य पुरतः आनीतवन्तः। तावती काले शाक्यराजः अन्ये केचन ज्येष्ठाः च तत्र सम्मिलिताः। नर्तक्यः सैनिकानाम् आहारे
निद्राजनकम् औषधं योजितवत्यः आसन् इत्यंशः विचारणात् प्रकाशितः अभवत्। अतः एव अशोकेन आहूते सत्यपि अङ्गरक्षकाः न आगतवन्तः आसन्, ये च सर्वदा रक्षणे सन्नद्धाः एव भवन्ति स्म। एतत् सर्वं श्रुत्वा शाक्यराजः एतेषाम् अपराधः तु अधुना ज्ञातः, परम् एतेषां प्रेषकाः के इति अस्माभिः इतः परं ज्ञातव्यम् अस्ति इति उक्तवान्। आम्, अवश्यं ज्ञातव्यः अंशः सः इति उक्तवान् यशः। अनुवर्तते।